ॐ नमो भगवते वासुदेवाय। श्रीशुक उवाच। कर्हिचित् सुखमासीनं स्वतल्पस्थं जगद्गुरुं पतिं पर्यचरद्भैष्मे व्यजनेन सखीजनैः। यस्त्वेतल्लीलया विश्वं सृजत्यत्यवतीश्वरः स हि जातः स्वसेतूनां गोपीथाय यदुष्वजः। तस्मिन्नन्तर्गृहे भ्राजन्मुक्तादामविलम्बिना विराजिते वितानेन दीपैर्मणिमयैरपि मल्लिकादामभिः पुष्पैर्द्विरेफकुलनादितैः जालरन्ध्रप्रविष्टैश्च गोभिश्चन्द्रमसोमलैः। पारिजातवनामोदवायुनोद्यानशालिना धूपैरगुर्जैराजञ्जालरन्ध्रविनिर्गतैः पयःफेननिभे शुभ्रे पर्यङ्के कशिपूत्तमे उपतस्थे सुखासीनं जगतामीश्वरं पतिं। वालव्यजनमादाय रत्नदण्डं सखीकरात् तेन बीजयति देवी उपासाञ्चक्रैश्वरम्। सोपाच्युतं कोणयति मणिनूपुराभ्यां रेजेऽङ्गुलीयवलयव्यजनाग्रहस्ता वस्त्रान्तगूढकुचकुङ्कुमशोणहारभासानितम्बधृतया च परार्ध्यकाञ्च्या तां रूपिणीं श्रियमनन्यगतिं निरीक्ष्य या लीलया धृततनोरनुरूपरूपा प्रीतस्मयन्नलककुण्डलनिष्ककण्ठवक्त्रोल्लसत्स्मितसुधां हरिराबभाषे। श्रीभगवानुवाच। राजपुत्रीप्सिता भूपैर्लोकपालविभूतिभिः महानुभावैः श्रीमद्भिरूपौदार्यबलोर्जितैः तान् प्राप्तानर्थिनो हित्वा चैद्यादीन् स्मरदुर्मदान् दत्ता भ्रात्रा स्वपित्रा च कस्मान्नो बवृषे समान्। राजभ्यो बिभ्यतः शुभ्रोः समुद्रं शरणं गतान् बलवद्भिः कृतद्वेषान् प्रायस्त्यक्तनृपासनान्। अस्पष्टवर्त्मनां पुंसामलोकपथमीयुषाम् आस्थिताः पदवीं शुभ्रोः प्रायः सीदन्ति योषितः। निष्किञ्चना वयं शश्वन्निष्किञ्चनजनप्रियाः तस्मात् प्रायेण न ह्याढ्या मां भजन्ति सुमध्यमे। ययोरात्मसमं वित्तं जन्मैश्वर्याकृतिर्भवः तयोर्विवाहो मैत्री च नोत्तमाधमयोः क्वचित्। वैदर्भ्ये तदभिज्ञाय त्वया दीर्घसमीक्षया वृता वयं गुणैर्हीना भिक्षुभिः श्लाघिता मुधा। अथात्मनोऽनुरूपं वै भजस्व क्षत्रियर्षभं येन त्वमाशिषः सत्या इहामुत्र च लप्स्यसे। चैद्यशाल्वजरासन्धदन्तवक्त्रादयो नृपाः मम द्विषन्ति वामोरुरुक्मी चापि तवाग्रजः। तेषां वीर्यमदान्धानां दृप्तानां स्मयनुत्तये आनीतासि मया भद्रे तेजोपहरता सदा। उदासीना वयं नूनन्नस्त्र्यपत्यार्थकामुकाः आत्मलभ्यास्महे पूर्णा गेहयोर्ज्योतिरक्रियाः। श्रीशुक उवाच। एतावदुक्त्वा भगवानात्मानं वल्लभामिव मन्यमानामविश्लेषात् तद्दर्पघ्न उपारमत्। इति त्रिलोकेशपदेस्तदात्मनः प्रियस्य देव्यश्रुतपूर्वमप्रियम् आश्रुत्य भीता हृदि जातवेपथुश्चिन्तां दुरन्तां रुदती जगामः। पदा सुजातेन नखारुणश्रिया भुवं लिखन्त्यश्रुभिरञ्जनासितैः। आसिञ्चति कुङ्कुमरोषितौ स्तनौ तस्थावधो मुख्यति दुःखरुद्धवाक्। तस्याः सुदुःखभयशोकविनष्टबुद्धेर्हस्ताच्छ्लथद्वलयतो व्यजनं पपात। देहश्च विक्लवधियः सहसैव मुह्यन् रम्भेव वायुविहता प्रविकीर्य केशान्। तद्दृष्ट्वा भगवान् कृष्णः प्रियायाः प्रेमबन्धनम् हास्यप्रौढिमजानन्त्याः करुणः सोऽन्वकम्पत। पर्यङ्कादवरुह्याशु तामुत्थाप्य चतुर्भुजः केशान् समुह्य तद्वक्त्रं प्रामृजत्पद्मपाणिना। प्रमृज्याश्रुगले नेत्रे स्तनौ चोपहतौ शुचा। आश्लिष्य बाहुना राजन्ननन्यविषयां सतीं सान्त्वयामास सान्त्वज्ञः कृपया कृपणां प्रभुः। हास्यप्रौढिभ्रमच्चित्तामतदर्हां सतां गतिः। श्रीभगवानुवाच। मा वैदर्भ्यसूयेथा जाने त्वां मत्परायणां त्वद्वचः श्रोतुकामेन क्ष्वेल्याचरितमङ्गने। मुखं च प्रेमसंरम्भस्फुरिताधरमीक्षितुं कटाक्षेपारुणापाङ्गं सुन्दरभ्रुकुटीतटम्। अयं हि परमो लाभो गृहेषु गृहमेधिनां यन्नर्मैर्नीयते यामः प्रियया भीरुभामिनी। श्रीशुक उवाच। सैवं भगवता राजन् वैदर्भी परिसान्त्विता ज्ञात्वा तत्परिहासोक्तिं प्रियत्यागभयञ्जहौ। बभाष ऋषभं पुंसां वीक्षन्ते भगवन्मुखं सव्रीडहासरुचिरस्निग्धापाङ्गेन भारत। रुक्मिण्युवाच। नन्वेवमेतदरविन्दविलोचनाः यद्वै भवान् भगवतो सदृशी विभुम्नः। क्व स्वे महिम्नभिरतो भगवांश्चधीशः क्वाहं गुणप्रकृतिरज्ञगृहीतपादा। सत्यं भयादिव गुणेभ्य उरुक्रमान्तश्चेते समुद्र उपलम्भनमात्र आत्मा। नित्यं कदिन्द्रियगणैः कृतविग्रहस्त्वं त्वत्सेवकैर्नृपपदं विधुतं तमोऽन्धं। त्वत्पादपद्ममकरन्दजुषां मुनीनां वर्त्मास्फुटं नृपशुभिर्ननु दुर्विभाव्यं। यस्मादलौकिकमिवेहितमीश्वरस्य भूमं स्तवेहितमथो अनुये भवन्तम्। निष्किञ्चनो ननु भवान्न यतोऽस्ति किञ्चित् यस्मै बलिं बलिभुजोऽपि हरन्त्यजाद्याः। नत्वा विदन्त्यसुतृपोऽन्तकमाढ्यतान्धाः प्रेष्ठो भवान् बलिभुजामपि ते पितुभ्यम्। त्वं वै समस्तपुरुषार्थमयः फलात्मा यद्वाञ्छया सुमतयो विसृजन्ति कृत्स्नम्। तेषां विभो समुचितो भवतः समाजः पुंसस्त्रियाश्च रतयोः सुखदुःखिनोर्न। त्वं न्यस्तदण्डमुनिभिर्गदितानुभाव आत्मात्मतश्च जगतामिति मे वृतोऽसि। हित्वा भवद्भृबुदीरितकालवेगध्वस्ताशिषोऽब्जभवनाकपतीन् कुतोऽन्ये। जाड्यं वचस्तव गदाग्रजयस्तु भूपान् विद्राव्य शार्ङ्गनिनदेन जहर्थमान् त्वम्। सिंहो यथा स्वबलिमीश पशून् स्वभागं तेभ्यो भयाद्यदुदधिं शरणं प्रपन्नः। यद्वाञ्छया नृपशिखामणयोऽङ्गवैन्यजायन्त नाहुषगयादय ऐकपत्यम्। राज्यं विसृज्य विविशुर्वनमम्बुजाक्षसीदन्ति तेऽनुपदवीन्तैहास्थिताः किम्। कान्यं श्रयेत तव पादसरोजगन्धमाघ्राय सन्मुखरितं जनदापवर्गम्। लक्ष्म्यालयं त्वविगणय्य गुणालयस्य मर्त्या सदोरुभयमर्थविविक्तदृष्टिः। तन्त्वानुरूपमभजं जगतामधीशमात्मानमत्र च परत्र च कामपूरम्। स्यान्मे तवाङ्घ्रिररणं श्रुतिभिर्भ्रमन्त्या यो वै भजन्तमुपयात्यनृतापवर्गः। तस्यास्युरच्युत नृपा भवतोपदिष्टा स्त्रीणां गृहेषु खरगोऽश्वबिडालभृत्याः। यत्कर्णमूलमरिकर्षणनोपयायाद्युष्मत्कथामृडविरिञ्च सभासु गीता। त्वक्ष्मश्रुरोमनखकेशपिनद्धमन्तर्मांसास्थिरक्तकृमिविट्कफपित्तवातं जीवच्छवं भजति कान्तमतिर्विमूढाया ते पदाब्जमकरन्दमजिघ्रती स्त्री। अस्त्वम्बुजाक्ष मम ते चरणानुराग आत्मन्रतस्य मयि चानतिरिक्तदृष्टेः। यर्ह्यस्य वृद्धयवुपात्तरज्योतिमात्रो मामीक्षसे तदुहनः परमानुकम्पा। नैवालीकमहं मन्ये वचस्ते मधुसूदन अम्बाया इव हि प्रायः कन्याया स्याद्रतिः क्वचित्। व्यूढायाश्चापि पुंश्चल्या मनोऽभ्येति नवन्नवं बुधो सतीन्न बिभृयात्तां बिभ्रदुभयच्युतः। श्रीभगवानुवाच। साध्वेतच्छ्रोतुकामैस्त्वं राजपुत्रि प्रलम्भिता मयोदितं यदन्वात्थ सर्वं तत्सत्यमेव हि। यान् यान् कामयसे कामान् मय्यकामाय भामिने सन्ति ह्येकान्तभक्तायास्तव कल्याणि नित्यदा। उपलब्धं पतिप्रेम पातिव्रत्यं च ते नघे यद्वाक्यैश्चाल्यमानाया नधेर्मय्यपकर्षिता। ये मां भजन्ति दाम्पत्ये तपसा व्रतचर्यया कामात्मानोपवर्गेशं मोहिता मम मायया। मां प्राप्य मानिन्यपवर्गसम्पदं वाञ्छन्ति ये सम्पद एव तत्पतिं ते मन्दभाग्यानिरयेऽपि ये नृणां मात्रात्मकत्वान्निरयः सुसङ्गमः। दिष्ट्या गृहेश्वर्यसकृन्मयि त्वया कृतानुवृत्तिर्भवमोचनी खलैः। सुदुष्करासौ सुतरान् दुराशिषो ह्यसुम्भराया निकृतिञ्जुषस्त्रियाः। न त्वादृशीं प्रणयिनीं गृहिणीं गृहेषु पश्यामि मानिनि यया स्वविवाहकाले। प्राप्तान् नृपानवगणय्य रहो हरो मे प्रस्थापितो द्विज उपश्रुतसत्कथस्य। भ्रातुर्विरूपकरणं युधि निर्जितस्य प्रोद्वाह पर्वणि च तद्वधमक्षगोष्ठ्याम्। दुःखं समुत्थमसहोऽस्मदयोगभीत्या नैवाब्रवीः किमपि तेन वयञ्जितास्ते। दूतस्त्वयात्मलभने सुविविक्तमन्त्रः प्रस्थापितो मयि चिरायति शून्यमेतत्। मत्वा जिहास इदमङ्गमनन्ययोग्यं तिष्ठेत तत्त्वयि वयं प्रतिनन्दयामः। श्रीशुक उवाच। एवं सौरतसंलापैर्भगवान् जगदीश्वरः स्वरतो रमया रेमे नरलोकं विडम्बयन्। तथान्यासामपि विभुर्गृहेषु गृहवानिव आस्थितो गृहमेधीयान् धर्मान् लोकगुरुर्हरिः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे कृष्णरुक्मिणी संवादो नाम षष्टितमोऽध्यायः। सर्वत्र गोविन्दनामसङ्कीर्तनं। गोविन्द गोविन्द।